శ్రేయకాయ కళ్యాణ నిధయ నిధయర్ధివేంకట నివాసాయ శ్రీనివాసాయ మంగళం శ్రీవేంకటేశ్వర అష్టోత్తర శతనామార్చన చేయటం వల్ల వెంకటేశ్వర స్వామి దయ మాత్రమే కాకుండా పితృదేవతల అనుగ్రహం కూడా లభిస్తుంది మరియు ఆపదలు తొలగి సంతోషం ఐశ్వర్యం కూడా కలుగుతాయి శ్రీవేంకటేశ్వర అష్టోత్తర శతనామావళి ప్రారంభ ॐ श्रीवेङ्कटेशाय नमः ॐ श्रीनिवासाय नमः ॐ लक्ष्मीपतये नमः ॐ अनामयाय नमः ॐ अमृतांशवे नमः ॐ जगद्वन्द्याय नमः ॐ गोविन्दाय नमः ॐ शाश्वताय नमः ॐ प्रभवे नमः ॐ शेषाद्रिनिलयाय नमः ॐ देवाय नमः ॐ केशवाय नमः ॐ मधुसूदनाय नमः ॐ अमृताय नमः ॐ माधवाय नमः ॐ कृष्णाय नमः ॐ श्रीहरये नमः ॐ ज्ञानपञ्जनाय नमः ॐ श्रीवत्सवक्षसे नमः ॐ सर्वेशाय नमः ॐ गोपालाय नमः ॐ पुरुषोत्तमाय नमः ॐ गोपीश्वराय नमः ॐ परञ्ज्योतिषे नमः ॐ वैकुण्ठपतये नमः ॐ अव्ययाय नमः ॐ सुधातनवे नमः ॐ यादवेन्द्राय नमः ॐ नित्ययौवनरूपवते नमः ॐ चतुर्वेदात्मकाय नमः ॐ विष्णवे नमः ॐ अच्युताय नमः ॐ पद्मिनीप्रियाय नमः ॐ धरापतये नमः ॐ धरा सुरपतये नमः ॐ निर्मलाय नमः ॐ देवपूजिताय नमः ॐ चतुर्भुजाय नमः ॐ चक्रधराय नमः ॐ त्रिधाम्ने नमः ॐ त्रिगुणाश्रयाय नमः ॐ निर्विकल्पाय नमः ॐ निष्कलङ्काय नमः ॐ निरातङ्काय नमः ॐ निरञ्जनाय नमः ॐ निराभासाय नमः ॐ नित्यतृप्ताय नमः ॐ निरुपद्रवाय नमः ॐ निर्गुणाय नमः ॐ गदाधराय नमः ॐ षाण्डपानये नमः ॐ नन्दकिने नमः ॐ शङ्खधारकाय नमः ॐ अनेकमूर्तये नमः ॐ अव्यक्ताय नमः ॐ कटिहस्ताय नमः ॐ वरप्रदाय नमः ॐ अनेकात्मने नमः ॐ दीनबन्धवे नमः ॐ आर्तलोक अभयप्रदाय नमः ॐ आकाशराजवरदाय नमः ॐ योगिहृत्पद्मममममममममममन्दिराय नमः ॐ दामोदराय नमः ॐ जगत्पालाय नमः ॐ पापघ्नाय नमः ॐ भक्तवत्सलाय नमः ॐ त्रिविक्रमाय नमः ॐ शिंशुमाराय नमः ॐ जटामकुटशोभिताय नमः ॐ शङ्खमद्योल्लसन्मञ्जुकिङ्किन्याढ्यकरण्डकाय नमः ॐ नीलमेघश्यामतनवे नमः ॐ बिल्वपत्रार्चनप्रियाय नमः ॐ जगद्व्यापिने नमः ॐ जगत्कर्त्रे नमः ॐ जगत्साक्षिणे नमः ॐ जगत्पतये नमः ॐ चिन्तितार्थप्रदायकाय नमः ॐ जिष्णवे नमः ॐ दाशार्हाय नमः ॐ दशरूपवते नमः ॐ देवकीनन्दनाय नमः ॐ शौरये नमः ॐ हयग्रीवाय नमः ॐ जनार्दनाय नमः ॐ कन्याश्रवणतारेज्याय नमः ॐ पीताम्बरधराय नमः ॐ अनघाय नमः ॐ वनमालिने नमः ॐ पद्मनाभाय नमः ॐ मृगयासक्तमानसाय नमः ॐ अश्वारूढाय नमः ॐ खड्गदारिणे नमः ॐ धनार्जनसमुत्सुकाय नमः ॐ घनसारलसन्मध्यकस्तूरितिलकोज्ज्वलाय नमः ॐ सच्चिदानन्दरूपाय नमः ॐ जिगन्मङ्गलदायकाय नमः ॐ यज्ञरूपाय नमः ॐ यज्ञभोक्त्रे नमः ॐ चिन्मयाय नमः ॐ परमेश्वराय नमः ॐ परमार्धप्रदाय नमः ॐ शान्ताय नमः ॐ श्रीमते नमः ॐ दोर्दण्डविक्रमाय नमः ॐ परात्पराय नमः ॐ परब्रह्मणे नमः ॐ श्रीविभवे नमः ॐ जगदीश्वराय नमः इति श्रीवेङ्कटेश्वर अष्टोत्तरशतनामावलिसम्पूर्णम्